सूर्यमुच्चिरन्तमनुमते मृणयान स्वस्ति अमृतं वै प्राणामृतमाप प्राणानेवायदास्तान्मुपक्वयते ओम असनीते पुनरस्मासि चेवट्टं अब्बाई चेवट्टंడి ओम असनीते पुनरस्मासि चक्षु पुनः प्राणिमहना देहि भोगं जगत्पश्येम सूर्यमुच्चिरन्तमनुमते मृणयान स्वस्ति अमृतं वै प्राणामृतमाप प्राणानेवायदास्तान्मुपक्वयते सुस्तुर भव वरद भव सुमुख भव सुप्रसन्न भव स्थिरासनं कुरु अध प्राण प्रतिष्ठापनं करिष्ये ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सबोमिं विश्वत वृत्वा अत्यदिष्ट दशांगुलं सांगं सायुधं सवाहनं सुसिक्तिं पत्नी पुत्र परिवार समेतं आंजनेय स्वामी आवाहयामि अक्षन्द्रवेणि स्वामी वार्ता आंजनेय स्वामी आवाहयामि स्थापयामि पूजयामि ओम पुरुष ये वेदकं सर्वं यद्भूतं यच्च भव्यं उतामृतत्वस्येषानः यदन्नेनादिरोहते मल्ली अक्षन्द्रवेण्डि आंजनेय स्वामिने नमः आसनं समर्पयामि हस्तयोः आर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि आर्घ्यं समर्पयामि आचमनीयं समर्पयामि कासिनि नीళ్లు చల్లండి స్వామి వారికి ఆకుతోటి నీళ్లు చల్లండి ओम तस्मात् विराट जायता विराजो अधिपुरुषः स जातो अत्यरिष्ठता पश्चात् भूमिमतः पुरः